महाबलशालिनौ। कश्चित् वनस्य समीपं शरभेन्द्रनामकः कश्चित् बलशाली आसीत्। प्रपञ्चे एव मत्तः अपि अधिकबलशाली नास्ति इति तस्य भावना आसीत्। यतः सः प्रतिदिनं वनं गत्वा काष्ठस्य महान्तं बन्धमेव आनयति स्म। सः बन्धः सामान्यबन्धस्य 10 गुणितभारयुक्तः भवति स्म। तावत् भारयुक्तं भारबन्धं गृहम् आनीय पत्नीं वदति स्म, अहं कलियुगस्य भीमः अस्मि, पश्यतु कियत् बृहत् बन्धम् आनीतवान् अस्मि इति। भीमकायः भवान् बलशाली स्यात् एव, कः न इति वदति, परन्तु भवान् महाबलसदृशः तु न इति वदति स्म शरभेन्द्रस्य पत्नी दुर्गावती। तदा शरभेन्द्रः कोपेन, वचनेन किं प्रयोजनं, मम अपेक्षया अधिकबलशालिनं तं दर्शयतु, तदा विश्वसिमि इति वदति स्म। एकस्मिन् दिने दुर्गावती घटं शिरसि संस्थाप्य जलम् आनेतुं कूपं गतवती। यदा सा कूपात् पात्रम् उद्धर्तुं प्रयत्नं कृतवती तदा भारात् तत् उपरि एव न आगतम्। सा बहु प्रयत्नं कृतवती, अन्ते अपि घटम् उपरि आनेतुम् अशक्नुवती। सा खेदेन रज्जुं तत्रैव संस्थाप्य रिक्तघटमेव स्वीकृत्य गृहं प्रति प्रस्थितवती। प्रतिगमनसमये वनमार्गे अन्यस्याः दिशः काचित् महिला लघुशिशुम् उन्नीय रिक्तघटं स्वीकृत्य जलार्थम् आगच्छन्ती आसीत्। सा दुर्गावतीं दृष्ट्वा, किमर्थं रिक्तघटं गृहीत्वा प्रत्यागच्छन्ती अस्ति भवती? कूपः शुष्कः जातः किम्? इति पृष्टवती। तथा न, कूपतः पात्रमेव बहिः न आगच्छति। प्रायशः 10 जनाः बलात् रज्जुम् आकर्षन्ति चेत् अपि तत् जलपात्रम् उपरि न आगच्छति इति मन्ये। कूपे कोऽपि पिशाचः अस्ति इति भाति मम इति उक्तवती दुर्गावती। तावदेव किल, मया सह आगच्छतु, भवती यावत् इच्छति तावत् जलम् उद्धृत्य ददामि इति उक्तवती सा महिला। दुर्गावती संशयेन एव तया सह गतवती। यदा कूपः प्राप्तः तदा दुर्गावती उक्तवती, अहं महता कष्टेन अपि जलम् उद्धर्तुमेव अशक्ता जाता, भवत्या कथं शक्येत इति। ततः सा रज्जुं गृहीत्वा पुनरपि प्रयत्नं कर्तुम् उद्युक्ता अभवत्। तावती काले महिलायाः कटौ उपविष्टः बालकः दुर्गावत्याः हस्ते स्थितां रज्जुं गृहीत्वा विनायासं पात्रम् उद्धृतवान्। दुर्गावती एतत् दृष्ट्वा दिग्भ्रान्ता अभवत्। बालकस्य साहाय्येन उभे अपि महिले सम्यक् स्नात्वा वस्त्राणि प्रक्षाल्य स्वघटं जलेन पूरितवत्यौ। मार्गे दुर्गावती तस्याः महिलायाः विषयान् सर्वान् सङ्गृहीतवती। एतस्मिन् मार्गे एव मम गृहम् अस्ति, मम पत्युः नाम महाबलः इति उक्त्वा महिला पुत्रेण सह गतवती। दुर्गावती गृहम् आगत्य प्रवृत्तं सर्वम् अपि पतिम् उक्तवती। एतस्मिन् प्रदेशे महाबलः अन्यः अस्ति वा? कुत्र तिष्ठति सः? अहम् इदानीम् एव संहरिष्यामि इति उक्तवान् शरभेन्द्रः। तस्य सहवासः सर्वथा मास्तु। सः यदि भवन्तं मारयेत् तर्हि मम गतिः का भवेत्? तस्य शिशुः एव यदि तावत् बलशाली अस्ति तर्हि तस्य शक्तिः कियती स्यात् इति आतङ्कमिश्रितस्वरेण उक्तवती दुर्गावती। शरभेन्द्रः पत्न्याः वचनम् उपेक्ष्यमाणः, श्वः प्रातः तस्य गृहस्य मार्गं दर्शयतु, अग्रिमं यथोचितम् अहं करिष्यामि
इति उक्तवान्। अनन्तरदिने सः शरं, धनुः, खड्गादिकं च स्वीकृत्य पत्न्या सह प्रस्थितवान्। महाबलस्य गृहगमनात् पूर्वं कूपस्य विषये ज्ञातुम् इच्छन् सः कूपस्य समीपं गतवान्। तस्मिन् समये एव महाबलस्य पत्नी अपि तत्र आगतवती। शरभेन्द्रः तस्याः हस्तात् पात्रं स्वीकृत्य कूपस्य अन्तः प्रेषित्वा, एतत् लघुपात्रम् उद्धर्तुं 10 जनाः आवश्यकाः किम् इति वदन् पात्रम् उद्धर्तुं प्रयत्नं कृतवान्। महता प्रयत्नेन पात्रं किञ्चित् उपरि आनीतवान् सः, परन्तु पात्रस्य भारः अधिकः आसीत् इत्यतः शरभेन्द्रः एव आकृष्टः जातः। यदि तस्मिन् क्षणे बालः शरभेन्द्रं न अग्रहीष्यत् तर्हि शरभेन्द्रः कूपे अपतिष्यत्। अनन्तरं सः बालः शरभेन्द्रस्य हस्तात् रज्जुं स्वीकृत्य विनायासं पात्रम् उद्धृतवान्। इदानीं वा विषयं ज्ञातवान् किल भवान्, तूष्णीं गृहं गच्छतु इति पतिम् उक्तवती दुर्गावती। अस्मिन् व्यवहारे किमपि इन्द्रजालम् अस्ति। अहं महाबलेन मिलित्वा सर्वं प्रत्यक्षं दृष्ट्वा एव प्रत्यागमिष्यामि इति उक्तवान् शरभेन्द्रः। भवतः ललाटे यत् लिखितं तत् मया परिवर्तयितुं शक्यते किम्? अहं तु भवता सह न आगमिष्यामि इति वदन्ती गृहं प्रति प्रस्थितवती दुर्गावती। सा महिला शरभेन्द्रम् उद्दिश्य, मम वचनं शृणोतु, भवान् अपि स्वस्य गृहं प्रति गच्छतु। मम पत्युः पुरतः आगमनं तावत् उत्तमं न इति उक्तवती। तथापि शरभेन्द्रः एतत् अनङ्गीकुर्वन् तस्याः गृहपर्यन्तं गतवान्। मम पतिः मृगयार्थं गतवान् अस्ति। एकवारम् एकं गजमेव सः खादति। अतः भवान् कुत्रापि निलीय ततः एव तं पश्यतु। पुरतः यदि गच्छति तर्हि भवन्तम् एव खादेत् सः इति उक्तवती महाबलस्य पत्नी। सा तम् एकस्मिन् महती पात्रे उपवेशितवती। तस्मिन् शरभेन्द्रः पादस्य अङ्गुलीनाम् आधारेण तिष्ठति चेत् एव बहिः प्रवर्तमानं द्रष्टुं शक्नोति स्म। सायङ्काले महान् चण्डमारुतः उद्भूतः। महाबलः गृहस्य अङ्गणम् आगत्य, अये गजं पक्ववती किम् इति उच्चस्वरेण पृष्टवान्। तस्य स्वरस्य उच्चतायाः कारणतः तत्र स्थितानि वस्तूनि सर्वाणि कम्पितानि। शरभेन्द्रः यस्मिन् पात्रे आसीत् तत् अपि कम्पितम्। तदा शरभेन्द्रः बहु भीतः जातः। एषः महाबलः मम अपेक्षया बलशाली इति तेन ज्ञातम्। महाबलस्य पत्नी उक्तवती, गजः सिद्धः अस्ति, खादितुम् आगच्छतु इति। किञ्चित् तिष्ठतु, कुत्रचित् मनुष्यस्य गन्धः आगच्छति। मनुष्यमांसं खादितवतः मम बहूनि दिनानि अतीतानि इति वदन् महाबलः गृहं परितः अन्वेषणं कृतवान्। यदा महाबलः दूरं गतवान् तदा तस्य पत्नी शरभेन्द्रस्य समीपं गत्वा, मम पतिः भोजनानन्तरं निद्राति, तदा अहं दीपं वातायने स्थापयामि। इतः भवतः निर्गमनार्थं सा एव सूचना। यदा सूचना प्राप्यते तदा अविलम्बेन निर्गच्छतु भवान्। पुनः कदापि अस्मिन् पार्श्वे पदम् अपि मा स्थापयतु इति सूचितवती। कदापि न आगमिष्यामि मातः, मया एतावता एव विवेकः प्राप्तः अस्ति इति उक्तवान् शरभेन्द्रः। रात्रौ कदाचित् वातायने दीपः दृष्टः। शरभेन्द्रः मन्दगत्या पात्रात् बहिः आगत्य वेगेन ततः धावितवान्। यावत् सः किञ्चित् दूरं गतवान् तावता महान् चण्डमारुतः आगतः। मनुष्यस्य गन्धः, मनुष्यस्य गन्धः
इति वचनानि श्रुतानि। एषः महाबलस्य स्वरः एव इति अवगच्छन् शरभेन्द्रः धावनस्य वेगं यावच्छक्ति वर्धितवान्। शरभेन्द्रस्य पृष्ठतः एव महाबलः अनुधावन् आगतवान्। चण्डमारुतः तु अनुवर्तमानः एव अस्ति। शरभेन्द्रस्य पादयोः शक्तिः यद्यपि नष्टा आसीत्, तथापि सः वायुकारणतः अग्रे गच्छन् अस्ति। सः अरण्याभिमुखं धावन् आसीत् इति कारणतः बाहुदूरं गतं चेत् अपि जनसञ्चारः न दृष्टः एव। अत्रान्तरे शरभेन्द्रेण किञ्चित् विचित्रं दृश्यं दृष्टम्। तस्य प्राणाः गताः इव। अरण्यमध्ये कश्चित् महाकायः वन्यप्राणिनः सर्वान् एकत्रीकृत्य तान् छित्त्वा खादन् अस्थीनि क्षिपन् आसीत्। कः भवान्? कः भवतः पृष्ठतः अनुधावन् अस्ति? इति सः महाकायः शरभेन्द्रं पृष्टवान्। कश्चित् महाबलः इति उक्तवान् शरभेन्द्रः कम्पमानस्वरेण। महाकायः कोपेन गर्जन्, वनस्य राक्षसः सन् अहम् अत्र अस्मि। एवं स्थिते अन्यः महाबलः कथं स्यात् लोके? आगच्छतु नाम सः, तस्य प्राणान् अपहरामि इति उक्तवान्। तस्मिन् समये महाबलः समीपम् आगतवान्। तेन सह आगतेन चण्डमारुतेन शरभेन्द्रः उपरि क्षिप्तः। तेन कारणेन सः कस्याचित् शाखायां लम्बमानः अतिष्ठत्। ततः एव सः महाबल-महाकाययोः मध्ये प्रचलितं युद्धं दृष्टवान्। तौ आभिमुखं स्थित्वा किञ्चित् कालं परस्परं दृष्टवन्तौ। अनन्तरं तयोः युद्धम् आरब्धम्। तयोः ताडनाक्रोशादिभिः शैलाः अपि भग्नाः जाताः। प्रातः पर्यन्तम् उभौ अपि एवमेव युद्धं कुर्वन्तौ युगपत् आकाशं प्रति उड्डीय मेघेषु अदृश्यौ जातौ। परन्तु तदा तदा गर्जनताडनादयः शब्दः तु श्रूयन्ते स्म। तयोः कस्य जयः अभवत् इति द्रष्टव्यम् इति बहुकालपर्यन्तं शरभेन्द्रः निरीक्षमाणः आसीत्। परन्तु तौ द्वौ भूमिं न अवतीर्णवन्तौ एव। अन्ते सः वृक्षात् अवतीर्य मार्गम् अन्विष्यन् गृहं गतवान्। एतस्य प्रकरणस्य अनन्तरं कदापि शरभेन्द्रः स्वशक्तेः विषये पत्न्याः अन्यस्य कस्यापि पुरतः वा न उक्तवान् एव। तस्मिन् प्रान्ते अद्यापि यदा मेघगर्जनं भवति तदा महाबलौ युद्धं कुरुतः एव स्तः इति वदन्ति जनाः। कथा समाप्ता।